ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां दलजिह्वां पूर्णचन्द्रनिभाननां नीलोत्पलदलप्रख्यां शत्रुसङ्घविदारिणीं नरमुण्डं तथा खड्गं कमलं वरदं तथा बिभ्राणां रक्तवदनां दंष्ट्रां घोररूपिणीम् अट्टहासनिरतां सर्वदा च दिगम्बरां शवासनस्थितां देवीं मुण्डमाला विभूषिताम् इति ध्यात्वा महादेवीं ततस्तु हृदयं पठेत् अथ श्रीकाली हृदयस्तोत्रम् ॐ कालिका घोररूपाडया सर्वकामफलप्रदा सर्वदेवस्तुता देवी शत्रुनाशं करोतु मे क्रों क्रों रूपजपाराध्या सदा च रुधिरा प्रिया भक्तानाम् अभयदात्री च पापविमो भव सुन्दरी ह्रीं स्वरूपा जगता माता च मुण्डधारी सर्वव्याधिहरा देवी पाहि मां शरणागतम् घोरदंष्ट्रकरास्य च महाघोरपराक्रमी सर्वशत्रुक्षयं कुरु रोगनाशं च मे कुरु कलिकालमही देवी सर्वसौख्यप्रदायिनी यः पठेत् प्रातरुत्थाय श्रीकाली हृदयं सदा तस्य शत्रुक्षयं याति धनधान्यसमन्वितः तेजस्वी वाग्मी च भवति लोके पूज्यः सर्वदा अथ श्रीकाली हृदयस्तोत्रम्